శ్రీగణేశాయ నమః. శ్రీ సరస్వత్యై నమః. శ్రీ గురుభ్యో నమః. షోడశ దిన సుందరాకాండ పారాయణంలో భాగంగా 16వ రోజైనటువంటి ఈరోజు చివరి రోజు 4 సర్గల పారాయణం చేసుకుందాం. 65, 66, 67, 68 4 సర్గల పారాయణం సులభంగా చేసుకుందాం. అథ శ్రీమద్ రామాయణే ఆది కావ్యే సుందరకాండే పంచషష్టితమః సర్గః. తతః ప్రస్రవణం శైలం గత్వా చిత్రకాననం ప్రణమ్య శిరసా రామం లక్ష్మణం చ మహాబలం. తతః ప్రస్రవణం శైలం గత్వా చిత్రకాననం ప్రణమ్య శిరసా రామం లక్ష్మణం చ మహాబలం. యువరాజం పురస్కృత్య సుగ్రీవమభివాద్య చ ప్రవృత్తిమథ సీతాయాః ప్రవక్తుముపచక్రముః. రావణాంతః పురే రోధం రాక్షసీభిశ్చ తర్జనం రామే సమనురాగం చ యశ్చాయం సమయః కృతః. ఏతదాఖ్యాంతి సే సర్వే హరయో రామసన్నిధౌ వైదేహీమక్షతాం శ్రుత్వా రామస్తోత్తరమబ్రవీత్. క్వ సీతా వర్తతే దేవి కథం చ మయి వర్తతే ఏతన్మే సర్వమాఖ్యాత వైదేహీం ప్రతి వానరాః. రామస్య గదితం శ్రుత్వా హరయో రామసన్నిధౌ చోదయంతి హనుమంతం సీతావృత్తాంతకోవిదం. శ్రుత్వా తు వచనం తేషాం హనుమాన్ మారుతాత్మజః ప్రణమ్య శిరసా దేవ్యై సీతాయై తాం దిశం ప్రతి. ఉవాచ వాక్యం వాక్యజ్ఞః సీతాయా దర్శనం యథా సముద్రం లంఘయిత్వాహం శతయోజనమాయతం. అగచ్చం జానకీం సీతాం మార్గమాణోదిదృక్షయా తత్ర లంకేతి నగరీ రావణస్య దురాత్మనః. దక్షిణస్య సముద్రస్య తీరే వసతి దక్షిణే తత్ర దృష్టా మయా సీతా రావణాంతఃపురే సతి. దక్షిణస్య సముద్రస్య తీరే వసతి దక్షిణే తత్ర దృష్టా మయా సీతా రావణాంతఃపురే సతి. సన్యస్య త్వయి జీవంతి రామా రామమనోరథం దృష్టా మే రాక్షసీ మధ్యే తర్జ్యమానా ముహుర్ముహుః. రాక్షసీభిర్విరూపాభిః రక్షితా ప్రమదావనే దుఃఖమాపాద్యతే దేవి తవా దుఃఖోచితా సతి. రావణాంతఃపురే రుద్ధా రాక్షసీభిః సురక్షితా ఏకవేణీధరా దీనా త్వయి చింతాపరాయణా. అధశయ్యా వివర్ణాంగీ పద్మినీ వహిమాగమే రావణాద్వినివృత్తార్థా మర్తవ్యకృత నిశ్చయా. దేవీ కథంచిత్ కాకుత్సః త్వన్మనా మార్గితా మయా ఇక్ష్వాకువంశ విఖ్యాతిం శనైః కీర్తయతా నఖా. సామయా నరశార్దూలా విశ్వాసముపపాదితా తతః సంభాషితా దేవి సర్వమర్థం చ దర్శితా. రామసుగ్రీవసఖ్యం చ శ్రుత్వా ప్రీతిముపాగతా నియతః సముదాచారో భక్తిశ్చాస్యాస్తథా త్వయి. ఏవం మయా మహాభాగా దృష్టా జనకనందిని ఉగ్రేణ తపసా యుక్తా త్వద్భక్తా పురుషర్షభా. అభిజ్ఞానం చ మే దత్తం యథావృత్తం తవాంతికే చిత్రకూటే మహాప్రాజ్ఞా వాయసం ప్రతి రాఘవ. విజ్ఞాప్యశ్చ నరవ్యాఘ్రః రామో వాయుసుతత్వయా అఖిలేనేహ యదృష్టం ఇతి మామాహ జానకి.
अयं चास्मै प्रदातव्यः यत्नात् सुपरिरक्षतः ब्रुवता वचनान्येवं सुग्रीवस्योपसृण्वतः। एष चूडामणिः श्रीमान् मया सुपरिरक्षितः मनःशिलायास्तिलकः गण्डपार्श्वे निवेशितः त्वया प्रणष्टे तिलके तं किल स्मर्तुमर्हति। एष निर्यातितः श्रीमान् मया ते वारिसम्भवः एतं दृष्ट्वा प्रमोदिष्ये व्यसने त्वामिवानघ जीवितं धारयिष्यामि मासं दशरथात्मजा जीवेयम् ऊर्ध्वं मासान्न जीवेयं रक्षसां वशमागता इति मामब्रवीत् सीता कृशाङ्गी धर्मचारिणी। रावणान्तःपुरे रुद्धा मृगीवोत्फुल्ललोचना एतदेव मया ख्यातं सर्वं राघव यथा सर्वथा सागरजले सन्तारः प्रविधीयताम्। एतदेव मया ख्यातं सर्वं राघव यथा सर्वथा सागरजले सन्तारः प्रविधीयताम्। तौ जाताश्वासौ राजपुत्रौ विदित्वा तच्छाभिज्ञानं राघवाय प्रदाय देव्या चाख्यातं सर्वमेवानुपूर्व्यात् वाचा सम्पूर्णं वायुपुत्रस्य शंसा। तौ जाताश्वासौ राजपुत्रौ विदित्वा तच्छाभिज्ञानं राघवाय प्रदाय देव्या चाख्यातं सर्वमेवानुपूर्व्यात् वाचा सम्पूर्णं वायुपुत्रस्य शंसा। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये सुन्दरकाण्डे पञ्चषष्टितमः सर्गः। अथ श्रीमद् रामायणे आदिकाव्ये सुन्दरकाण्डे षष्ठतमः सर्गः। एवमुक्तो हनुमता रामो दशरथात्मजः तं मनिं हृदये कृत्वा प्ररुरोध स लक्ष्मणः। अथ श्रीमद् रामायणे आदिकाव्ये सुन्दरकाण्डे षट्षष्टितमः सर्गः। एवमुक्तो हनुमता रामो दशरथात्मजः तं मणिं हृदये कृत्वा प्ररुरोध स लक्ष्मणः। तन्तु दृष्ट्वा मनिश्रेष्ठं राघवः शोककर्षितः नेत्राभ्यामश्रुपूर्णाभ्यां सुग्रीवमिदमब्रवीत् यथैव धेनुस्रवति स्नेहद्वत्सस्य वत्सला तथा ममापि हृदयं मणिरत्नस्य दर्शनात्। मणिरत्नमिदं दत्तं वैदेह्याश्मश्रेवण च मणिरत्नमिदं दत्तं वैदेह्याश्वशुरेण मे वधूकाले यथा बद्धम् अधिकं मूर्ध्नि शोभते। अयं हि जलसम्भूतः मणिसज्जनपूजितः यज्ञे परमतुष्टेन दत्तशक्रेण धीमता। राम इमं दृष्ट्वा मणिश्रेष्ठं यथा तातस्य दर्शनम् अद्यास्म्यवगतः सौम्यः वैदेहस्य तथा विभोः। इमं दृष्ट्वा मणिश्रेष्ठं यथा तातस्य दर्शनम् अद्यास्म्यवगतः सौम्यः वैदेहस्य तथा विभोः। अहं हि शोभते तस्याः प्रियाया मूर्ध्नि मे मणिः आस्याद्य दर्शनेनाहं प्राप्तां तामिव चिन्तये। किमाह सीता वैदेही ब्रूहि सौम्य पुनः पुनः पिपासुमिव तोयेन सिञ्चन्ती वाक्यवारिणा। इतस्तु किं दुःखतरं यदि मम वारिसम्भवं मणिं पश्यामि सौमित्रे वैदेहीमागतं विना।
चिरं जीवति वैदेही यदि मासं धरिष्यति क्षणं सौम्य न जीवेयं विना तामसि ते क्षणा मामपि तं देशं यत्र दृष्टा मम प्रिया न तिष्ठेयं क्षणमपि प्रवृत्तिमुपलभ्य च कथं सा मम शुश्रोणि भीरुः सती तदा भयावहानां घोराणां मध्ये तिष्ठति रक्षसाम् शारदस्तिमिरोन्मुक्तः नूनं चन्द्र इवाम्बुदैः आवृतं वदनं तस्य न विराजति राक्षसैः किमाहसीता हनुमन् तत्त्वतः कथयाद्य मे एतेन खलु जीविष्ये भेषजेनातुरो यथा किमाहसीता हनुमन् तत्त्वतः कथयाद्य मे किमाहसीता हनुमन् तत्त्वतः कथयाद्य मे एतेन खलु जीविष्ये भेषजेनातुरो यथा मधुरा मधुरालाप किमाहमभामिनी मद्विहीना वरारोहा हनुमान् कथयस्व मे दुःखतरं प्राप्य कथं जीवति जानकी मधुरा मधुरालाप किमाहमभामिनी मद्विहीना वरारोहा हनुमान् कथयस्व मे दुःखतरं प्राप्य कथं जीवति जानकी इत्यार्षे श्रीमद् रामायणे आदिकाव्ये सुन्दरकाण्डे षट्षष्टितमः सर्गः। अथ श्रीमद् रामायणे आदिकाव्ये सुन्दरकाण्डे सप्तषष्टितमः सर्गः। एवमुक्तस्तु हनुमान् राघवेन महात्मना सीताया भाषितं सर्वं न्यवेदयत राघवे। एवमुक्तस्तु हनुमान् राघवेन महात्मना सीताया भाषितं सर्वं न्यवेदयत राघवे। इदमुक्तवती देवी जानकी पुरुषर्षभा पूर्ववृत्तमभिज्ञानं चित्रकूटे यथा तथं सुखसुप्ता त्वया सार्धं जानकी पूर्वमुत्थिता वायसः सहसोत्पत्य विददारस्तनान्तरे पर्यायेन च सुप्तस्त्वं देव्यङ्के भरताग्रजा पुनश्च किल पक्षी सह देव्या जनयति व्यथाम् पुनः पुनरुपागम्य विददारभृशं किल ततस्त्वं बोधितस्तस्याः शोणितेन समुक्षितः वायसेन च तेनैव सततं बाध्यमानया बोधितः खलु देव्या त्वं सुखः सुप्तः परन्तप तां तु दृष्ट्वा महाबाहो दारिताञ्च अशीविष इव क्रुद्धः वायसेन च तेनैव सततं बाध्यमानया बोधितः खलु देव्या त्वं सुखः सुप्तः परन्तप तां तु दृष्ट्वा महाबाहो दारिताञ्च स्तनान्तरे आशीविष इव क्रुद्धः निःश्वसन्नभ्यभाषताः नखाग्रैः केन ते भीरु दारितन्तुस्तनान्तरं कः क्रीडति सरोषेण पञ्चवक्त्रेण भोगिना निरीक्षमाणः सहसा वायसं समवैक्षथाः नखैः सरुधिरैः निरीक्षमाणः सहसा वायसं समवैक्षथाः नखैः सरुधिरैस्तीक्ष्णैः तामेवाभिमुखस्थितं सुतः किल सशक्रस्य वायसः पततां वरः धरान्तरचरः शीघ्रं पवनस्य गतौ समः ततस्तस्मिन् महाबाहो
ते क्षणः वायसे त्वं कृताः क्रूरां मतिं मतिमतां वर सदर्भं संस्तराद्गृह्य ब्रह्मास्त्रेण ह्ययो यजयः सदीप्त इव कालाग्निः जज्वालाभिमुखः खगम् क्षिप्तवांस्त्वं प्रदीप्तं हि दर्भन्तु वायसं प्रति ततस्तु वायसं दीप्तः सदर्भोऽनुजगामः सपित्रा च परित्यक्तः सुरैश्च समहर्षिभिः त्रीन् लोकान् सम्परिक्रम्य त्रातारं नाधिगच्छति पुनरेवागतस्त्रस्तः त्वत्सकाशमरिन्दमा सतं निपतितं भूमौ शरण्यः शरणागतं वधार्हमपि काकुत्सः कृपया पर्यपालयः मोघमस्त्रं न शक्यन्तु कर्तुमित्येव राघव भवांस्तस्याक्षिकाकस्य हिनस्ति स्म स दक्षिणं रामत्वां स नमस्कृत्य राज्ञे दशरथाय च विसृष्टस्तु तदा काकः प्रतिपेदे स्वमालयम् एवमस्त्रविदां श्रेष्ठः सत्त्ववाञ्छीलवानपि किमर्थमस्त्रं रक्षस्सु न योजयति राघवः सनागानापि गन्धर्वाः नासुरा न मरुद्गणाः न च सर्वे रणे शक्ताः रामं प्रति समासितुं तस्य वीर्यवतः कश्चित् यद्यस्ति मयि सम्भ्रमः क्षिप्रं सुनिशितैर्बाणैः हन्यतां युधि रावणः भ्रातुरादेशमाज्ञाय लक्ष्मणो वा परन्तपः स किमर्थं नरवरः न मां रक्षति राघवः शक्तौ तौ पुरुषव्याघ्रौ वायुवग्निसमतेजसौ सुराणामपि दुर्धर्षौ किमत्र मामुपेक्षितः ममैव दुष्कृतं किञ्चित् महदस्ति न संशयः समर्थौ सहितौ यन्मान् नावेक्ष्येते परन्तपौ वैदेह्यावचनं श्रुत्वा करणं शाश्रुभाषितं पुनरप्यहमार्यां ताम् इदं वचनमब्रवीत् तच्छोकविमुखो रामः देवि सत्येन ते शपे रामे दुःखाभिभूते तु लक्ष्मणः परितप्यते कथञ्चित् भवति दृष्टा न कालः परिशोचितुम् इमं मुहूर्तं दुःखानाम् अन्तं द्रक्ष्यसि भामिनि तावुभौ नरशार्दूलौ राजपुत्रावनिन्दितौ त्वद्वर्षनकृतोत्साहौ लङ्कां भस्मीकरिष्यतः हत्वा च समरे रौद्रं रावणं सह बान्धवं राघवस्त्वां वरारोहे स्वां पुरीं नयते ध्रुवं यत्तु रामो विजानीयात् अभिज्ञानमनिन्दिते प्रीतिसञ्जननं तस्य प्रदातुं त्वमिहार्हसि साभिवीक्ष दिशः सर्वा वेण्युद्ग्रथनमुत्तमम् मुक्त्वा वस्त्राद्धदौ मह्यं मणिमेतं महाबला प्रतिगृह्य मणिं दिव्यं तव हेतो रघोद्वः शिरसा तां प्रणामार्याम् अहमागमने त्वरे गमने च कृतोत्साहम् अवेक्ष्य वरवर्णिनि विवर्धमानं च हित्माम् उवाच जनकात्मजा अश्रुपूर्णमुखी दीना बाष्पसन्दिग्धभाषिणी ममोत्पतनसम्भ्रान्ता शोकवेगसमाहता हनुमान् सिंहसङ्काशौ उभौ तौ रामलक्ष्मणौ
ममोत्पतनसम्भ्रान्ता शोकवेगसमाहता हनुमान् सिंहसङ्काशौ उभौ तौ रामलक्ष्मणौ सुग्रीवं च समामत्यं सर्वान् ब्रूयाह्यनामयम् यथा च स महाबाहुः मां तारयति राघवः अस्माद्दुःखाम्बुसंरोधात् त्वं समाधातुमर्हति यथा च स महाबाहुः मां तारयति राघवः अस्माद्दुःखाम्बुसंरोधात् त्वं समाधातुमर्हसि इमं च तीव्रं मम शोकवेगं रक्षोभिरेभिः परिबस्यमानम् इमं च तीव्रं मम शोकवेगं रक्षोभिरेभिः परिभर्त्सनं च ब्रूयास्तु रामस्य गतः समीपं शिवस्य तेऽध्वास्तु हरप्रवीरा इमं च तीव्रं मम शोकवेगं रक्षोभिरेभिः परिभर्त्सनं च ब्रूयास्तु रामस्य गतः समीपं शिवश्च तेऽध्वास्तु हरिप्रवीरा एतत्तवार्या नृपराजसिंह सीतावचः प्राह विषादपूर्वम् एतच्च बुद्ध्वा गदितं मया त्वं श्रद्धत्स्व सीतां कुशलां समग्राम् एतत्तवार्या नृपराजसिंह सीतावचः प्राह विषादपूर्वम् एतच्च बुद्ध्वा गदितं मया त्वं श्रद्धत्स्व सीता कुशलां समग्राम् इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये सुन्दरकाण्डे सप्तषष्टितमः सर्गः। अथ श्रीमद् रामायणे आदिकाव्ये सुन्दरकाण्डे अष्टषष्टितमः सर्गः। अताहमुत्तरं देव्याः पुनरुक्तः स सम्भ्रमः तव स्नेहान्नरव्याघ्र सौहार्दादनुमान्यवै अताहमुत्तरं देव्याः पुनरुक्तः स सम्भ्रमः तव स्नेहान्नरव्याघ्र सौहार्दादनुमान्यवै एवं बहुविधं वाच्यः रामो दाशरथिः स्वया यथा मामाप्नुयात् शीघ्रं हत्वा रावणमाहवे एवं बहुविधं वाच्यः रामो दाशरथिस्त्वया यथा मामाप्नुयात् शीघ्रं हत्वा रावणमाहवे यदि वा मन्यसे वीरा वसैकाहमरिन्दमा कस्मिंश्चित् संवृते देशे विश्रान्तश्वो गमिष्यसि मम चाप्यल्पभाग्यायाः सान्निध्यात्तव वीर्यवान् अस्य शोकविपाकस्य मुहूर्तं साद्विमोक्षणम् गते हि त्वयि विक्रान्ते पुनरागमनाय वै प्राणानामपि सन्देहः मम स्यान्नात्र संशयः तवादर्शनजः शोकः भूयो मां परितापयेत् दुःखपराभूतां दुर्गतां दुःखभागिनीम् अयं च वीरसन्देहः तिष्ठतीव ममाग्रतः सुमहांस्त्वत्सहायेषु हर्युक्षेषु श्रीहरीश्वर कथन्नु खलु दुष्पारं तरिष्यन्ति महोदधिं तानि हर्युक्षसैन्यानि तौ वा नरवरात्मजौ त्रयाणामेव भूतानां सागरस्यास्य लङ्घने शक्तिस्वाद्यैन ते यस्य वायोर्वातव वा नखा तदस्मिन् कार्यनिर्योगे वीरैवं दुरतिक्रमे किं पश्यसि समाधानं त्वं हि कार्यविदां वरः काममस्य त्वमेवैकः कार्यस्य परिसाधने पर्याप्तः परवीरघ्न यशस्यन्ते बलोदयः
बलैः समग्रैर्यदि मां हत्वा रावणमाहवे विजयस्वां पुरीं रामो नयेत्तत्सदृश स्यात् नये स्याद्यश बलैः समग्रैर्यदि मां हत्वा रावणमाहवे विजयी स्वां पुरीं रामो नयेत्तत् स्याद्यशस्करम् यथाहं तस्य वीरस्य वनादुपधिनावृता रक्षसा तद्भयादेव तथा नार्हति राघवः बलैस्तु सङ्कुलां कृत्वा लङ्कां परबलार्दनः मां नयेद्यदि काकुत्सः तत्तस्य सदृशं भवेत् तद्यथा तस्य विक्रान्तम् अनुरूपं महात्मनः भवत्याः वशूरस्य तथा त्वमुपपादय तदर्थोपहितं वाक्यं प्रसृतं हेतुसंहितं निशम्याहं ततः शेषं वाक्यमुत्तरमब्रुवम् देवि हर्युक्षसैन्यानाम् ईश्वरः प्लवतां वरः सुग्रीवः सत्त्वसम्पन्नः तवार्थे कृतनिश्चयः तस्य विक्रमसम्पन्नाः सत्त्ववन्तो महाबलाः मनःसङ्कल्पसम्पाताः निदेशे हरयस्थिताः येषां नोपरि नाधस्तात् न तिर्यक्सज्जते गतिः न च कर्मसु सीदन्ति महत्स्वमिततेजसः असकृत्तैर्महाभागैः वानरैर्बलदर्पितैः प्रदक्षिणीकृता भूमिः वायुमार्गानुसारिभिः मद्विशिष्टाश्च सन्ति तत्र मनौकसः मत्तः प्रत्यवरं वरः कश्चित् नास्ति सुग्रीवसन्निधौ अहं तावदिह प्राप्तः किं पुनस्ते महाबलाः न हि प्रकृष्टाः प्रेक्ष्यन्ते हीतरे जनाः तदलं परितापेन देवि मन्यर्व्यपैतु ते एकोत्पातेन वै लङ्कां एष्यन्ति हरियूथपाः मम पृष्ठगतौ तौ च चन्द्रसूर्याविबोधितौ त्वत्सकाशं महाभागे नृसिंहावागमिष्यतः अरिघ्नं सिंहसङ्काशं क्षिप्रं द्रक्ष्यसि राघवं लक्ष्मणं च धनुष्पाणिं लङ्काद्वारमुपस्थितम् नखदंष्ट्रायुधान् वीरान् सिंहशार्दूलविक्रमान् वानरान् वानरेन्द्राभान् क्षिप्रं द्रक्ष्यसि सङ्गतान् शैलाम्बुदनिकाशानां लङ्कामलयसानुषु नर्धतां कपिमुख्यानाम् अचिराच्छ्रोष्यसि स्वनम् निवृत्तवनवासञ्च त्वया सार्धमरिन्दमम् अभिषिक्तमयोध्यायां क्षिप्रं द्रक्ष्यसि राघवम् तथा मया वाग्भिरदीनभाषिणा शिवाभिरिष्टाभिरभिप्रसादिता जगामशान्तिं मम मैथिलात्मजा तवासि शोकेन तथाभिपीडिता ततो मया वाग्भिरदीनभाषिता शिवाभिरिष्टाभिरभिप्रसादिता जगामशान्तिं मम मैथिलात्मजा तवासि शोकेन तदाभिपीडिता रामभद्रमहेश्वास रघुवीरनृपोत्तमा भो दशास्यान्तकास्माकं रक्षां देहि श्रियञ्चते इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये सुन्दरकाण्डे अष्टषष्टितमः सर्गः यदक्षरपदभ्रष्टं मात्राहीनं च यद्भवेत् तत्सर्वं क्षम्यतां देव नारायण नमोऽस्तु ते कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यद्यः सकलं परस्मै नारायणायेति समर्पयामि इति श्रीमन्नारायणीयेति समर्पयामि।
మంగళం కోసలేంద్రాయ మహనీయ గుణాత్మనే చక్రవర్తి తనూజాయ సార్వభౌమాయ మంగళం. శ్రియకాంతాయ కళ్యాణ నిధయే నిధయేర్థినాం శ్రీవేంకటనివాసాయ శ్రీనివాసాయ మంగళం. సర్వం శ్రీరామార్పణమస్తు, సర్వం శ్రీకృష్ణార్పణమస్తు, సర్వం శ్రీ సీతారామార్పణమస్తు. ఓం తత్సత్. సర్వే భవంతు సుఖినః, సర్వే సంతు నిరామయాః, సర్వే భద్రాణి పశ్యంతు, మా కశ్చిద్ దుఃఖభాగ్ భవేత్. హరి ఓం. షోడశ దిన సుందరాకాండ పారాయణంలో భాగంగా 16వ రోజైనటువంటి ఈరోజు మనం 4 సర్గల పారాయణం చేసుకున్నాం. అలాగే మొత్తం రామాయణం సుందరకాండ మొత్తం కూడా ఏ ఆటంకం లేకుండా కూడా సంపూర్ణం చేసుకున్నాం. ఆ హనుమత్ సమేత శ్రీ సీతారామ లక్ష్మణుల యొక్క సంపూర్ణమైనటువంటి అనుగ్రహం ప్రతి ఒక్కళ్ళకు లభించింది. శ్రీ సీతారామార్పణమస్తు. జై శ్రీరామ్, జై శ్రీరామ్, జై శ్రీరామ్.